श्रीरुद्र उवाच जितन्त आत्मविद्वर्यस्वस्तये स्वस्तिरस्तु मे भवताराधसाराद्धं सर्वस्मा आत्मने नमः। नमः पङ्कजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे सङ्कर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो नमो निरुद्धाय हृषीकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिषदे नमः। नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे नम ऊर्ज इषेत्रय्याः पतये यज्ञरेतसे तृप्तिदाय च जीवानान्नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषाय स्थवीयसे नमस्त्रैलोक्यपालाय सह ओजोबलाय च अर्थलिङ्गाय नभसे नमोऽन्तर्बहिरात्मने नमः पुण्याय लोकाय अमुष्मै भूरिवर्चसे प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्मविपाकाय मृत्यवे दुःखदाय च नमस्त आशिषाम् ईशमनवे कारणात्मने नमो धर्माय बृहते कृष्णायाकुण्ठमेधसे पुरुषाय पुराणाय साङ्ख्ययोगेश्वराय च शक्तित्रयसमेताय मीढुषे ओहङ्कृतात्मने चेताकूतिरूपाय नमो वाचो विभूतये दर्शनन्नो दिदृक्षूणान् देहि भागवतार्चितम् रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं स्निग्धप्रावृड्घनश्यामं सर्वसौन्दर्यसङ्ग्रहम् चार्वायतचतुर्बाहुसुजातरुचिराननं पद्मकोशपलाशाक्षं सुन्दरभ्रुसुनासिकम् सुद्विजं सुकपोलास्यं समकर्णविभूषणं प्रीतिप्रहसितापाङ्गम् अलकैरूपशोभितम् लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलयहारनूपुरमेखलम् शङ्खचक्रगदापद्ममालामण्युत्तमर्धिमत् सिंहस्कन्धत्विषो बिभ्रत्सौभगग्रीवकौस्तुभम् श्रियानपायिन्या क्षिप्तनिकषाश्मोरसोल्लसत् पूररेचकसंविघ्नवलिवल्गुदलोदरम् प्रतिसङ्क्रामयद्विश्वन्नाभ्यावर्तगभीरया श्यामश्रोण्यधिरोचिष्णुदुकूलस्वर्णमेखलम् समचार्वङ्घ्रिजङ्घोरुनिन्नजानुसुदर्शनं पदाशरत्पद्मपलाशरोचिषा नखद्युभिर्नोऽन्तरघं विधुन्वता प्रदर्शयस्वीयम् अपास्तसाध्वसम्पदं गुरो मार्गगुरुस्तमोजुषाम् एतद्रूपम् अनुध्येयम् आत्मशुद्धिम् अभीप्सताम् यद्भक्तियोगो भयदस्वधर्मम् अनुतिष्ठताम् भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनाम् स्वाराज्यस्याप्य अभिमत एकान्तेनात्मविद्गतिः तन्दुराराध्यम् आराध्य सताम् अपि दुरापया एकान्तभक्त्या को वाञ्छेत्पादमूलं विना बहिः यत्र निर्विष्टम् अरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन्वीर्यशौर्यविस्फूर्जितभ्रुवा क्षणार्धेनापि तुलयेन स्वर्गं नापुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किम् उताशिषः थानघाङ्घ्रेस्तव कीर्तितीर्थयोरन्तर्बहिस्नानविधूतपाप्मनाम् भूतेष्व अनुक्रोशसु सत्त्वशीलिनां स्यात्सङ्गमोऽनुग्रह एष नस्तव न यस्य चित्तं बहिरर्थविभ्रमन्तमो गुहायाञ्च विशुद्धम् आविशत् यद्भक्तियोगानुगृहीतम् अञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिम् यत्रेदं व्यज्यते विश्वं विश्वस्मिन् अवभाति यत् तत्त्वं ब्रह्म परं ज्योतिराकाशम् इव विस्तृतं यो माययेदं पुरुरूपया सृजद्बिभर्ति भूयः क्षपयत्य अविक्रियः
यद्भेदबुद्धिः सद् इवात्मदुःस्थया त्वम् आत्मतन्त्रं भगवन् प्रतीमहि क्रियाकलापैरिदं एव योगिनः श्रद्धान्विताः साधु यजन्ति सिद्धये भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च त एव कोविदाः त्वमेक आद्यः पुरुषः सुप्तशक्तिस्तया रजः सत्त्वतमो विभिद्यते महान् अहङ्खं मरुद् अग्निवार्धराः सुरर्षयो भूतगणा इदं यतः सृष्टं स्वशक्त्येदम् अनुप्रविष्टश्चतुर्विधं पुरम् आत्मांशकेन अथो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते हृषीकैर्मधुसारघं यः स एष लोकान् अतिचण्डवेगो विकर्षसि त्वं खलु कालयानः भूतानि भूतैरनुमेयतत्त्वो घनावलीर्वायुरिवाविषह्यः प्रमत्तम् उच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसम् त्वम् अप्रमत्तः सहसाभिपद्यसे क्षुल्लेलिहानो हिरिवाखुम् अन्तकः कस्त्वत्पदाब्जं विजहाति पण्डितो यस्ते औवमानव्ययमानकेतनः विशङ्कयास्मद्गुरुरर्चति स्म यद्विनोपपत्तिं मनवश्चतुर्दश अथ त्वम् असि नो ब्रह्मन् परमात्मन् विपश्चिताम् विश्वं रुद्रभयध्वस्तम् अकुतश्चिद्भया गतिः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।